नागकवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्रीछन्दैरितः ताराबीजं शिवासक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फनामनिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः बुधरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् ङ्गम् अश्वसेनस्तु पादावस्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयान्तु धनञ्जयः तक्षको दक्षिणे पातु नैरृत्यां शङ्खपालकः महापद्मप्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः वोर्ध्वं चैरावतो धस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः इति नागकवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्रीछन्दैरितः ताराबीजं शिवासक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फनामनिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः बुधरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गम् अश्वसेनस्तु पादावस्वतरोवतु। वासुकिः पातु मां प्राच्ये आग्नेया तु धनञ्जयः तक्षको दक्षिणे पातु नैरृत्यां शङ्खपालकः महापद्मप्रतीच्यां तु वायव्यां शङ्खनीलकः गुत्तरे कम्बलः पातु ईशान्यां नागभैरवः गोर्ध्वं चैरावतो धस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः इति नागकवचम् नागराजस्य देवस्य कवचं, कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्रीछन्दैरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फनामनिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गम् अश्वसेनस्तु पादाभस्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयान्तु धनञ्जयः तक्षको दक्षिणे पातु नैरृत्यां शङ्खपालकः महापद्म प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतो धस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः इति नागकवचम्